शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चाधिभिरपि प्रणन्तुं स्तोतुं भवतमकृतपुण्यः प्रभवति तनीयां सम्पांशुं तव चरणपङ्केरुहवहम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं सौरिः कथमपि सहस्रेण शिरसा हरः संक्षुभ्येनं भजति वसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदो निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतदनः त्वमेका नैवासि प्रकटित